ఓం శ్రీ గణేశాయ నమః. శ్రీ గురుభ్యో నమః. శ్రీమాత్రే నమః. త్రిపుర మహిమ్న స్తోత్రం శ్లోక 51 to 61. న్యాసం కృత్వా గణేశగ్రహ భగన మహాయోగిని రాశిపీఠై షడ్భి శ్రీమాతృకావర్ణ సహిత बहुकलैरष्टवाग्देवताभिः सश्रीकण्ठादियुग्मै विमलनिजतनौ केशवातैश्च तत्स्वै त्रिंशत्वश्च तथैव भगवती भवतीं यस्मरेत् सत्वमेव. सुरपतिपुरलक्ष्मी जृम्भनातीतलक्ष्मी प्रभवति निजगेहे यस्य दैवं त्वमार्वे. तव विविधकलानां पात्रभूतस्य तस्या त्रिभुवनविदिता सा जृम्भते कीर्तिरेश्च. मातत्वं भूर्भुवस्वः महर्षि नृतपः सत्यलोकश्च सूर्ये द्वाराज्ञाचार्यशुक्रा किभिरपि निगमा ब्रह्माभिप्रोतशक्ति. प्राणायामादियत्नै कलयसि सकलं मानसं ध्यानयोगं येषां तेषां सपर्यभवति सुरकृता ब्रह्म ते ज्ञानते च. क्वमेव बुद्धिर्वाचा परमविदिशो मन्दसरणी क्व ते माता ब्रह्म प्रमुखः विदुषामाप्तवचसाम्. आभून्मे विस्फूर्ति परतरमहिं न स्तव स्तुति प्रसिद्ध्यं क्षन्तव्यं बहुलतरचापल्यमिह मे. प्रसीद परदेवते मम हृदि प्रभूतं भयं विदारय वितरिद्रतां धवल देहि सर्वज्ञतां. निदेहि करुणानिधे चरणपद्मयुग्मं स्वकं निवारय ज्ञानं जरामृत्ति त्रिपुरसुन्दरी श्रीशिवे. इति त्रिपुरसुन्दरी स्तुतिमिमां पठेद्यः सुधी स सर्वदुरिताटवीपटलचण्डदानावल. भवेन्मनसि वाञ्छितप्रदितसिद्धिवृद्धिर्भवेत् अनेकविधसम्पदां पदमनन्तुल्यो भवेत्. पृथ्वीपालप्रकटमकुटसग्रजो राजिताङ्घ्रिविद्युत्पुञ्जनतिनुति समाराधितो बाधितारी विद्या सर्वकलयति हृदव्याकरोति प्रवच. लोकाश्चर्यनवनवपदैरिन्दुबिम्बप्रकाशै सङ्गीतं गिरिजे कवित्वसरणि चाम्नाय वाक्यस्मृते वाक्यानं हृदि तावकीनचरण द्वन्द्वं च सर्वज्ञतां. श्रद्धां कर्मणि कालिके त्रिविपुल श्रीजृम्भनं मन्दिरे सौन्दर्यं वपुषि प्रकाशमतुलं प्राप्नोति विद्यान् कवि. भूष्यं वैद्युषमद्यते दिनकर किरणाकरमकारा तेजः सुव्यक्तं भक्तिमार्गं निगमनिगदितं दुर्गमं योगमार्गम्. आयुष्यं ब्रह्मपोष्यं हरगिरिविशदां कीर्तिमभ्येतभूमौ देहान्ते ब्रह्मपारं परशिवचरणाकरमप्येति विद्वान्. दुर्वासासमहित दिव्यमुनीश्वरेण विद्याकलयुवति मन्मदमूर्तिनैतत् स्तोत्रं व्यदायि रुचिरं
त्रिपुराम्बिकाय वेदाङ्गमैकपटली विदितैक्यमूर्ते सदसदनुग्रहनिग्रहगृहीत मुनिविग्रहो भगवान् सर्वासामुपनिषदां दुर्वासा च यति देशिकप्रथमः। ओम इति श्री दुर्वासा मुनीन्द्रेण विरचितं श्री शक्ति महिमा स्तोत्रम संपूर्णम्। ओम कैलाह्रीं असकालाह्रीं सकलाह्रीं कैलाह्रीं असकालाह्रीं सकलाह्रीं कैलाह्रीं असकालाह्रीं सकल। सर्वमंगल